सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमः श्लोकः। अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थानाकम्पयन् वसुमतीमगवेषयस्त्वम्। पदच्छेदः। अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेषयः त्वम्। अन्वयः। त्वं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् अन्तर्जलम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेषयः। त्वम् अन्तर्जलं जलमध्यं प्रविश्य वसुमतीम् अगवेषयः। त्वं श्रीवराहमूर्तिः भगवान् विष्णुः तदनु जलप्रवेशानन्तरम् अन्तर्जलम् आविश्य जलमध्यं प्रविश्य कीदृशम् अन्तर्जलं सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् अन्तर्जलम्। सङ्कुलनक्रचक्रं सङ्कुलः सङ्कीर्णः नक्रः ग्राहः यः गजेन्द्रं कर्षति स्म सः। चक्रं समूहः सङ्कुलानां नक्राणां चक्राणि यस्मिन् तत् अन्तर्जलम्। वराहमूर्तेः दर्शनेन भीत्या इतस्ततः भ्रमन्तः ग्राहाणां समूहाः यस्मिन् तत् अन्तर्जलम्। भ्राम्यत्तिमिङ्गिलकुलं तिमिङ्गिलः मत्स्यविशेषः। तिमिमत्स्यः गिलन्ति इति तिमिङ्गिलाः महामत्स्याः अनेकयोजनायामविस्ताराः। भ्राम्यन्ति इतस्ततः सञ्चरन्ति तिमिङ्गिलानां कुलानि यस्मिन् तत् अन्तर्जलम्। कलुषोर्मिमालम् वराहमूर्तेः पतनहेतोः क्षुब्धजलत्वात् कलुषाः आविलाः मलिनाः ऊर्मिमालाः ऊर्मीणां मालाः तरङ्गसमूहाः वीचिमालाः यस्मिन् तत् अन्तर्जलम्। अन्तर्जलम् इत्यस्य विशेषणत्रयं सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् अन्तर्जलम्। तथा भूत अन्तर्जलं जलमध्यं प्रविश्य त्वं भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीम् अगवेषयः। भीषणरवेण भीषणः भयानकरसः भीषणो रवः शब्दः तेन भयङ्करशब्देन रसातलस्थान् रसातले पाताले तिष्ठन्ति तान् पातालवासिनः जनान् आकम्पयन् आसमन्तात् कम्पयन् स्तोतॄणां मुनीनां विषये परिणादः परिणद्य इति ज्ञातम्। रसातलस्थानां विषये भीषणरव इति भगवतः भक्तेषु अभक्तेषु च भेद इति विवेकः। आकम्पयन् वसुमतीम् अगवेषयः वसुमतीं भूमिं निजप्रियां भूमिं वसूनि धनरत्नानि सन्ति अस्याः इति वसुमती ताम् अगवेषयः अन्वेषणम् अकरोः भूमेः अन्वेषणं कृतवान्। गवेष मार्गणे इत्यस्मात् लङि परस्मैपदे मध्यमपुरुषे एकवचनम्। श्रीवराहमूर्तिः जलप्रवेशानन्तरं यत्र भगवद्दर्शनेन भीताः ग्राहाः इतस्ततो भ्रमन्ति यत्र भ्रमन्तः तिमिङ्गिलानां समूहाः सञ्चरन्ति एवं कलुषाः अतिभीषणाः ऊर्मिमालाश्च सन्ति तत्र समुद्रजले मध्यं प्रविश्य रसातलस्थान् भयेन चकितान् कुर्वन् भूमेः अन्वेषणम् अकरोत्। अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेषयस्त्वम्।
ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ धन्यवादः।